सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् कुग्रामवासी नगरं प्रति प्रस्थितवान्। अरण्यमार्गेण सुदूरप्रयाणं कृतं तेन। महता श्रमेण एव प्रयाणं कृत्वा सः नगरं प्राप्नोत्। दीर्घप्रयाणात् सः बुभुक्षया पिपासया च पीडितः आसीत्। अनतिदूरे एव प्रासादसदृशं महत् गृहं दृष्टम्। सः तत् उपसर्प्य द्वारशब्दं कृतवान्। केनापि द्वारं न उद्घाटितम्। द्वित्रवारं यदा पुनः पुनः शब्दः कृतः तदा गृहस्वामी धनिकः एव आगत्य उद्घाटितवान्। सः कुग्रामवासी स्वस्य पिपासायाः निवारणाय जलम् अयाचत्। तदीयमलिनवस्त्रदर्शनात् एव धनिकः क्रुद्धः। भोः, अल्पस्य जलस्य निमित्तं किं त्वया मम विश्रान्तेः भग्ना कृतः? भोः, अल्पस्य जलस्य निमित्तं किं त्वया मम विश्रान्तेः भङ्गः कृतः? धिक् त्वां, बिन्दुमात्रं जलमपि न प्राप्यते अत्र इति उक्त्वा क्रोधेन एव सशब्दं द्वारं पिहितवान्। कुग्रामवासी निराशतया अग्रे गतः। अन्यः कश्चित् दयालुः तस्मै जलं भोजनं च दत्तवान्। भगवान् भवन्तं चिरसुखिनं करोतु इति उक्त्वा सः ग्रामवासी नगरे स्वकार्यं समाप्य गृहं प्रति गतवान्। तस्य गृहं तिष्ठति अरण्यपरिसरे एव। कदाचित् सः धनिकः मृगयार्थं मित्रैः सह अरण्यं गतवान्। तदवसरे मित्रेभ्यः पृथग्भूतः सः मार्गभ्रष्टः सन् बहुधा अटितवान्। अटनसमये अश्वः मृतः अपि। अरण्यात् निर्गमनाय मार्गम् अजानन् सः अरण्ये पादाभ्यां बहुधा अटितवान्। रात्रिः अपि जाता। अन्ते तेन सुदूरे कश्चन प्रकाशः दृष्टः। तस्यां दिशि अगच्छन् सः। तद् आसीत् तस्य कुग्रामवासिनः एव गृहम्। सः धनिकं सादरं स्वागतीकृत्य पानाय जलं दत्तवान्। खादनाय रुचिपूर्णानि फलानि दत्तवान्। शयनाय स्वस्य मञ्चमेव तस्मै दत्त्वा यथाशक्ति शय्यायाः मृदुतां परिकल्प्य स्वयं भूमौ शयनं कृतवान्। प्रातः अल्पाहारं सज्जीकृत्य दत्त्वा धनिकेन सह निर्गत्य समीपस्थम् अपरं ग्रामं प्राप्य प्रयाणाय अश्वं व्यवस्थाप्य नगरं प्रति गमनाय मार्गमपि सूचितवान्। तदा धनिकः कटौबद्धेषु सुवर्णनाणकेषु कानिचन निष्कास्य तस्मै कुग्रामीणाय कृतज्ञतापूर्वकं दातुम् उद्यतः। कुग्रामवासी तद् निराकुर्वन्, महोदय, प्रायः केभ्यश्चित् मासेभ्यः पूर्वं मया भवद्गृहम् आगतम् आसीत् इति उक्त्वा तद्दिने प्रवृत्तं सर्वं श्रावयित्वा अवदत्। जीवने धनम् आगच्छेत् गच्छेत् च। जीवने धनं मुख्यं न। यस्मिन् काले यस्य या आवश्यकता भवेत् सा पूरणीया। तादृशव्यवहारवान् एव उत्तमत्वेन ख्यातः भविष्यति इति। धनिकः लज्जया शिरः अवनमय्य ततः निर्गतवान्।